नमो नमः। अहम् प्राणानन्दः किञ्चित् वक्तुकामः अस्मि। मृत्युर्मामृतं गमय इत्यस्य विषयोपरि अत्र कथितमस्ति। हे परमेश्वर, हे परमात्मन्, मां मृत्योः अमृतं गमय, अर्थात् अमृतम्, अर्थात् यत्र अमरता वर्तते, यत्र मृत्योः भयः नास्ति, सा अवस्था अमृतमयी कथ्यते। मह्यं भवान् मृत्योः अमृतत्वं प्रति नयतु। मृत्योः दुःखदम् अस्ति, मृत्योः दुःखदम् अस्ति, भवान् मां मृत्योः अमृताङ्ग प्रति नयतु इति। मृत्योः दुःखकरम् अस्ति, हानिकरम् अस्ति, यदा कश्चित् म्रियते तदा गृहे सर्वे क्रन्दनं कुर्वन्ति, बान्धवाः, आत्मीयाः, परिजनाः सर्वे दुःखं कुर्वन्ति। अतः अस्माभिः कदापि दुःखसमये क्रन्दनादिकं न कर्तव्यं, क्रन्दनादिकं न कृत्वा कथं वयं दुःखात् मुक्ता भविष्यामः, तस्मिन् विषये चिन्ता करणीया। मृत्योः माम् अमृतं गमय, यतोहि मृत्योः दुःखं प्रयच्छति अस्मभ्यं, यतोहि मृत्युना वयं पीडिताः भवामः, अतः मृत्युं न कः अपि इच्छति। अतः हे परमेश्वर, भवानेव अस्माकं रक्षक, भवती सा शक्तिर्वर्तते यया शक्त्या भवानेव मां मृत्योः रक्षितुं मां जीवयितुं समर्थः अस्ति। अतः प्रार्थना क्रियते, अमृतं प्रति मां नयतु इति। अमृतं यत्र मृत्युः न भवति, अमृतम् अर्थात् यत्र अमरता वर्तते, यत्र मरणस्य भावः नास्ति, सा अवस्था अमरता कथ्यते। अत्र जन्मस्य मृत्युः निश्चितम् इति सत्यम्, परन्तु अत्र मृत्युर्न भविष्यति इति कथनं नास्ति। मृत्युः अवश्यं भविष्यति, यः जन्म स्वीकरोति स अवश्यं मृत्युं प्राप्स्यति। जातस्य मृत्युः ध्रुवम् इति, जातः कदापि मृत्युः जीवितुं न शक्नोति। अत्र अमृतत्वम् अर्थात् अमरता भवति, मनुष्यस्य अमरता अर्थात् मोक्षप्राप्तिर्भवति, अमरता अर्थात् रोगात् मुक्तिः भवति। यत्र रोगाः न भवन्ति, यस्य जीवने सुखानि एव भवन्ति, सा एव अमरता कथ्यते। हे प्रभो, वयं पीडिताः स्म, ज्वरेण पीडिताः कदाचित् भवामः, कदाचित् दैवदण्डेन वयं पीडिताः भवामः, कदाचित् अस्माकं कारणात् वयं पीडिताः भवामः। हे परमात्मा परमेश्वरः,
अस्मभ्यम ईदृशी शक्ति प्रदया यथा वयम स्वतः एव दुखात् मुक्ताः भूत्वा परमात्मानं प्रति गमिष्यामः। परमात्मा परमात्मनः प्राप्तिः एव भवद्भिः भवति। यदा भवन्तः दयां कुर्वन्ति तदा एव अस्माकं प्राप्तिः परमात्मना सह भवति। वयं परमात्मानं प्राप्तुं तदा एव शक्नुमः यदा परमात्मनः प्रीतिर्भवति। अर्थात् हे परमात्मन्, भवान् अस्मान् तादृशान् योग्यान् कुर्वन्तु येन वयं भवत्साक्षात्कारकर्तुं शक्ष्यामः। यद्यपि मृत्युः कदाचित् भविष्यति नास्ति चिन्ता, परन्तु ईदृशी स्थितिरागच्छतु यत् सुखेन सर्वं भवतु। देहहानिः केवलं मृत्युर्न भवति, मानसिकावस्थानां जर्जरता एव, मानसिकावस्थानां हीनीकरणमेव मृत्युर्भवति। मानसिकी अवस्था यदा निकृष्टा भवति, यदा रुग्णा भवति, चिन्ताजन्या भवति, सा अवस्था अपि मृत्युः कथ्यते। हे परमात्मा परमेश्वर, भवान् एव अस्माकं कर्ता, भवन्तः एवं कारयन्तु येन रोगात् मुक्ताः भूत्वा, सांसारिकसमस्यायाः मुक्ताः भूत्वा, सामाजिकसमस्यायाः मुक्ताः भूत्वा, पारिवारिकसमस्यायाः मुक्ताः भूत्वा, सर्वकारीयसमस्यायाः मुक्ताः भूत्वा, सर्वाभ्यः समस्याभ्यः मुक्ताः भूत्वा वयं शेषकार्यम् अन्तिमकार्यं भगवद्दर्शनरूपकार्यं भगवत्प्राप्तिजन्यकार्यं कर्तुं समर्थाः भवेम इति। भगवत्प्राप्तिः एव भगवतः दयया भवति, न अन्येषां दयया। गुरवः दयां कुर्वन्ति इति सत्यम्, सन्यासिनः दयां कुर्वन्ति इति सत्यवचनं, किन्तु प्रभोः करुणां विना सफलता न प्राप्यते। मृत्योः एव तदा अमरता प्राप्यते यदा परमात्मा परमेश्वरः वाञ्छति। यदि परमात्मा परमेश्वरः इच्छां करिष्यति तदा अस्माकं कृते सुखम् आगमिष्यति। हे परमात्मा परमेश्वरः, अस्माकं दुःखं दूरं भवतु, अस्माकं प्रति सुखं समागच्छतु, वयं सुखेन प्रोत्साहिताः भूत्वा उत्तमानि कार्याणि कुर्युः। वयं सुखेन प्रीताः भूत्वा उत्तमानि कार्याणि कुर्याम, एतेनैव अस्माकं कल्याणम् इति वयं चिन्तयाम। यदा वयं कल्याणमयं कार्यं करिष्यामः, अस्माकं देहत्यागः अपि सुखदः भविष्यति। यथा न्यायवादिनः, ज्ञानवादिनः, समदर्शिनः, तत्त्वजीविनः, स्थितप्रज्ञाः यथा आचरन्ति, वयं तथैव आचरणं कृत्वा भगवत्प्राप्तिं प्रति गमिष्यामः इति अन्तर्भावना वर्तते। अस्माकम् अन्तर्भावना भवतः दयया एव सम्भवतु इति वयं प्रार्थनां कुर्मः। शरीरनाशः न नाशः भवति, दुःखानां नाशः एव अस्माकं कारणं। दुःखं नश्यतु, सुखम् एव प्राप्नुयात् इति
वयं प्रार्थयामः। यः जन्म स्वीकरोति स मृत्युं प्राप्नोति, कदाचित् कस्मिन् दिने प्राप्स्यति तत्र नास्ति चिन्ता, परन्तु यद्वद् वयं स्थास्यामः तद्वत् स्वकीयं कार्यं कृत्वा सुखेन मृत्युं प्राप्स्यामः इति निवेदनं कुर्मः। नमो नमः।